ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಈ ದಿನ ನಾನು ಹದಿನಾರರಿಂದ ಇಪ್ಪತ್ತನೇ ಶ್ಲೋಕದವರೆಗೆ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಇವತ್ತಿಗೆ ಭಕ್ತಿಯೋಗದ ಇಪ್ಪತ್ತು ಶ್ಲೋಕಗಳು ಸಹ ಸಂಪೂರ್ಣ ಆಗುತ್ತೆ ಸರ್ವಾರಂಭ ಪರಿತ್ಯಾಗಿಭಕ್ತ ಸಮೀ ಪ್ರಿಯ यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी परित्यागि भक्तिमानसमीप्रियः समशस्त्रौ च मित्रे च ततामानापमानयोः शीतोष्णासुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्तिरमतिर्भक्तिमा मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्दधानामपरमा देवमी प्रियाः को तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो じヤハ